नमो नमः। अस्याम् EPG संस्कृतपाठशालायाम् अत्र भवतां सर्वेषां स्वागतम्। अहमस्मि राधावल्लभः त्रिपाठी। अहं सागरविश्वविद्यालये संस्कृतस्य आचार्यः आसम्। राष्ट्रीयसंस्कृतसंस्थाने कुलपतित्वेनापि मया 5 वर्षाणि कार्यं सम्पादितम्। यत् पत्रम् अस्माभिः सम्प्रति अध्येतव्यं तस्य नाम वर्तते भाषासंस्कृतिः इतिहासश्च। एतत् पत्रान्तर्गतम् अस्माभिः संस्कृतपरम्परासम्मतस्य भारतीयस्य इतिहासस्य विशिष्य अध्ययनं विधीयते। पूर्वस्मिन् पाठ्यांशे भारतीयस्य इतिहासस्य अथवा भारतीयपरम्परायाम् इतिहासस्य किं स्वरूपं, का इतिहासस्य अवधारणा, अस्मत्परम्परायाम् अस्माकं ऋषीणां दार्शनिकानां चिन्तने कालस्य किं स्वरूपं, कालस्य या अवधारणा वर्तते अस्माकं दर्शने, तेन अस्माकम् इतिहासबोधः इतिहासनिरूपणं कथं प्रभावितः इत्यपि अस्माभिः पूर्ववर्तिनि पाठ्यांशे विचारः कृतः। अनन्तरं च आधुनिकैः यः इतिहासः कथ्यते, हिस्ट्री इति पदेन यस्य निरूपणम् आधुनिकविषयदृष्ट्या विधीयते, तस्य कः सम्बन्धः, किं वा तारतम्यं तत्र पार्थक्यं वर्तते अस्मत्परम्परासम्बन्धस्य इतिहासस्य इत्यपि विचारं विधाय अस्माभिः अस्माकं परम्परायां यः इतिहासः इति कथ्यते सः व्यापकतरः वर्तते। तत्र कालस्य चक्राकारगतिः, शङ्खवलयाकारगतिः, ऐकरेखिकी गतिः इति बहुविधाः कालगतयः तत्र निरूपिताः भवन्ति, प्रतिफलिताः भवन्ति इति अस्माभिः अवलोकितम्। अनन्तरं तस्य इतिहासस्य प्रतिपादनं कथं वेदेषु प्राप्यते, क्वचित् सङ्केतरूपेण, क्वचित् दाशराजयुद्धवर्णनेन विशदं तस्य प्रतिपादनं जातम् इति अस्माभिः अवलोकितम्। एवं च इतिहासस्य आद्यं यत् स्वरूपम्, इतिहासनिरूपणं यत् अस्माभिः प्राचीनतमं प्राप्यते तत् ऋग्वेदे वैदिकसंहितासु च प्राप्यते। इतिहासस्य उल्लेखाः अपि, इतिहासशब्दस्यापि उल्लेखाः वेदेषु विशिष्य अथर्ववेदे प्राप्यन्ते इति अस्माभिः पूर्वम् अवलोकितम्। एतत्तु अस्माभिः यत् पूर्वं पठितं तस्य मया किञ्चित् संक्षेपः प्रस्तुतः। अस्मिन् प्रकृते पाठ्यांशे अस्माभिः पुराणसाहित्ये इतिहासस्य निरूपणं विशिष्य विचार्यते। तत्र पुराणेषु इतिहासस्य विकासः कथं समजायत इति पूर्वम् अपि अस्माभिः सूचितं वर्तते, किन्तु अस्मिन् पाठ्यांशे पुराणानि कति सन्ति, केषु पुराणेषु कीदृशः इतिहासः विशिष्य प्रतिफलितः, पुराणां विभाजनं कथं विधीयते, पुराणानां च इतिहासेन कः सम्बन्धः इति विशिष्य अध्ययनस्य विषयः वर्तते। तत्र नानाविधाः इतिहासाः, सांस्कृतिकः इतिहासः, भौगोलिकः इतिहासः, सामाजिकः इतिहासः, राजनैतिकः इतिहासः कथं पुराणेषु प्रतिफलितः, पुराणानां भौगोलिकदृष्ट्या विभाजनं कथं कर्तुं शक्यते इत्यपि अस्माभिः अत्र अस्मिन् पाठ्यांशे विचार्येत। अनन्तरं च किं महत्त्वं वर्तते भारतीयस्य इतिहासस्य बोधाय पुराणानाम् इत्यपि विचारं वयम् अस्मिन् पाठ्यांशे विधास्यामः। प्रथमं तावत् पुराणानां परम्परा इति विचारणीयः विषयः वर्तते। इतिहासपुराणाभ्यां वेदं समुपब्रह्मयेत् इति पारम्परिकी उक्तिः प्रसिद्धा वर्तते, सर्वैः संस्कृतच्छात्रैः ज्ञातप्राया स्यात्। अत्र इतिहासः पुराणं च वेदस्य समुपब्रह्मणम् इति उक्तम्। किं नाम समुपब्रह्मणं? समुपब्रह्मणं नाम व्याख्यात्मको विस्तारः। वेदेषु यानि यानि तत्त्वानि सूत्ररूपेण सङ्केतितानि तेषां जनानां सुखावबोधाय व्याख्यानं पुराणेषु क्रियते स्म। एवं वेदानां समवर्ती पुराणसाहित्यं विकासं प्राप। वेदेषु इतिहासस्य तत्त्वान्यपि सूक्ष्मतया उन्मीलितानि इति अस्माभिः प्राक् उक्तमेव। तस्य इतिहासस्यापि उपब्रह्मणं विस्तारः पुराणकारैर्विहितः। अस्माभिः एतदपि पूर्वं सूचितं यत् लोकवृत्तम् इतिहासपुराणयोर्विषयः इति न्यायभाष्यकारेण वात्स्यायनेन प्रतिपादितम्। अत एव
वेदेषु आध्यात्मिकं वृत्तमपि वर्तते, आध्यात्मिकीनाम् अनुभूतीनां कीर्तनं तत्र भवति। पुराणेषु तु मुख्यतया लोकवृत्तमेव सूच्यते। लौकिकाः विषयाः, लोकस्य इतिहासः तत्र ऐतिह्यं वा तत्र सूच्यते। अत एव इतिहासप्रतिपादनदृष्ट्या पुराणानां विशिष्यमहत्त्वं वर्तते इति वयं वक्तुं शक्नुमः। अस्माकं परम्परायां पुराणं यथा वेदः अनादिः वर्तते, अपौरुषेयः वर्तते, तथैव पुराणमपि अनादिकीर्तितम्। इतिहासः पुराणं गाथाः नाराशंसश्च षष्ठे आदौ परमपुरुषम् अनुजग्मुः इति अथर्ववेदे ऋषिः वर्णयति। यदुद्धरणं पूर्वस्मिन् पाठ्यांशे मया अथर्ववेदस्य सूचितम् उल्लिखितं, तत्र वयम् एतद् अवलोकयामः। तथैव बृहदारण्यकोपनिषद्यपि त्रयो वेदाः इतिहासः पुराणं च परमपुरुषस्य निःश्वसितम् इति वर्णितं वर्तते। अत एव यथा वेदाः सन्ति तथैव पुराणं गाथाः नाराशंसश्च अस्माकं प्राचीनतमं साहित्यं वर्तते। प्राचीनतमसाहित्यनिधयः एते वर्तन्ते। इतिहासस्य तत्र महत्त्वं किमपि वर्तते अस्मिन् प्राचीनसाहित्ये इति वयं वक्तुं शक्नुमः। पुराणस्य पञ्चलक्षणानि अस्माभिः पूर्वं सूचितानि सन्ति। पुनरपि तानि स्मारणीयानि सन्ति। वायुपुराणे कूर्मपुराणे च पुराणं पञ्चलक्षणं प्रतिपादितं। अयं श्लोकः वायुपुराणे कूर्मपुराणे च आयाति। सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणं। पुराणं पञ्चलक्षणम् इति यत् अत्र प्रतिपादितं, तत्र सृष्टेः कथम् उद्भवः सञ्जातः इति सर्गविषये निरूपणं विधीयते। वंश इति विषये सूर्यवंशः चन्द्रवंशः इति उभयोः वंशयोः विस्तरेण वर्णनं विधीयते। मन्वन्तरप्रकरणे प्रत्येकं मनोः कालावधिमनुसृत्य तस्य वर्णनं भवति। वंशानुचरिते अन्यराजवंशानां वर्णनं भवति। इत्थं पुराणस्य पञ्चलक्षण्याम् अस्यां सर्वाः कोटयः याः पुराणसम्बद्धाः सन्ति ताः वस्तुतः इतिहाससम्बद्धाः सन्ति। तासु कोटिषु इतिहासस्यैव निरूपणं भवति। अन्यदपि एकं लक्षणं पुराणस्य वायुपुराणे प्रतिपादितं। पुरा अनति इति पुराणम् इति अनया व्युत्पत्त्या पुरा पुरावृत्तं यस्मात् यस्य कारणात् अनति श्वसिति। प्रत्यक्षमिव श्वसन्निव अस्माकं पुरतः प्रादुर्भवति। पौराणिकं पुरा गतं वृत्तं तत् पुराणं। येन पुरागतं वृत्तं पुराणं वा वृत्तं प्राचीनं वा वृत्तं साक्षात् क्रियते, साक्षात् कार्यते तत् पुराणम्। अतः प्रत्यक्षमिव अतीतं यत्र वर्णेत तत् पुराणम् इति लक्षणं वर्तते। अनेन लक्षणेनापि पुराणस्य इतिहासेन सह घनिष्ठः सम्बन्धः वर्तते इति वयं वक्तुं शक्नुमः। वायुब्रह्माण्डपुराणयोस्तु पुराणस्य इतिहासस्य च अभेद एव प्रतिपादितः। इदं यो ब्राह्मणो विद्वान् इतिहासं पुरातनं शृणुयात् श्रावयेद्वापि इति इतिहासं पुराणं च एकमेव तत्र कथितम्। एतस्य पुराणस्य इतिहासस्य च पाठः विधीयते स्म इति अनेकेषु पुराणेषु सूचितं वर्तते। पद्मपुराणे कथितम् इतिहासमिमं पुण्यं शाण्डिल्योऽपि मुनीश्वरः पठते चित्रकूटस्थो। तो अयमेव इतिहासः, इदमेव पुराणम् इति अभिन्नतया वर्णनं कृतं। तस्य पाठः क्रियते आश्रमेषु इत्यपि तत्र सूचितम्। इदानीं पुराणानां विभाजनविषये अस्माभिः विचारः क्रियते। पुराणानां विभाजनं तिसृषु कोटिषु कर्तुं शक्यते। महापुराणानि, उपपुराणानि, औपपुराणानि च। सम्प्रदायदृष्ट्या तु वैष्णव शैव शाक्त सौर जैन बौद्धपुराणानि इति विभाजनं कर्तुं शक्यते। तत्र महापुराणानि एतद् पद्यं वर्तते। अयं श्लोकः परम्परायां प्रसिद्धः वर्तते। तत्र अक्षरगणनया अक्षराणां वा निर्देशेन महापुराणानां वर्णनं कृतं। भवन्तः एतत् स्मरन्तु। एतद् अत्यन्तमेव महत्त्वपूर्णं वर्तते। कथं महापुराणानां नामकीर्तनम् अस्माकं परम्परायां विधीयते। मद्वयं भद्वयं चैव ब्रत्रयं वचतुष्टयम् अनापलिङ्गकूस्कानि पुराणानि पृथक् पृथक्। तो मवर्णेन अत्र आरभ्यमाणे द्वे नामनि मत्स्यपुराणं मार्कण्डेयपुराणं च। बकारब्धनामनि अपि द्वे भविष्यपुराणं भागवतपुराणं च। ब्रकारेण आरभ्यमाणानि त्रीणि ब्रह्माण्डपुराणं ब्रह्मपुराणं ब्रह्मवैवर्तं च। वामन विष्णु वराह वायु इति चतुर्णां पुराणानां नामसु वकारः आद्याक्षरः वर्तते। अवशिष्टानि पुराणानि सन्ति यानि तानि अ न प लिङ् ग कूस्काक्षरैः परिगणितानि भवन्ति। तेन अग्नि नारद पद्म लिङ्ग गरुड कूर्म स्कन्दपुराणानि कीर्त्यन्ते। सम्प्रदायानुरोधेन क्वचित्
शिवपुराणं महापुराणं मन्यते, क्वचित् देवी भागवतमपि महापुराणं मन्यते। एते नानामतानि महापुराणानां गणनासु भवन्ति। एतत् 18 महापुराणानां गणनं परम्परया प्राप्यते। उपपुराणानामपि गणनम् अस्माकं परम्परायां प्राप्यते। तत्रापि 18 संख्या निर्धारिता वर्तते, किन्तु अन्यान्यपि मतानि तत्र उपपुराणानां संख्याविषये सन्ति। तेन सर्वथा निश्चित्य एकमतेन 18 संख्या निर्धारयितुम् उपपुराणानां न शक्यते। गरुडपुराणे एतानि नामानि मया लिख्यन्ते। सनत्कुमार, नारसिंह, स्कांद, शिव, शिवधर्म, आश्चर्य, नारदीय, कापिल, वामन, औष्णश, ब्रह्मांड, वारुण, कालिका, माहेश्वर, सांब, सौर, पाराशर, मारीच, भार्गव पुराणानि 18 उपपुराणानि गरुडपुराणे वर्णितानि सन्ति। अत्र वामन ब्रह्माण्डपुराणयोरपि समावेशो विहितः। एते महापुराणेष्वपि कीर्तिते, यथा अस्माभिः पूर्वम् अवलोकितम्। अन्यानि मतानि सन्ति। तेषां मतानाम् अनुसारेण क्वचित् चण्डीपुराणं, मानवपुराणं, गणेशपुराणं, नन्दपुराणं, विष्णुधर्मोत्तरपुराणं, दुर्वासापुराणं, माहेश्वरपुराणं, भार्गवपुराणं, कल्किपुराणम् उपपुराणेषु गणनीयानि इति। उपपुराणानि वस्तुतः 30 अधिकानि भवन्ति। अन्यान्यपि उपपुराणानि सन्ति। एतेषाम् उपपुराणानां देशविशेषेण स्थलविशेषेण सम्बन्धः वर्तते। तस्य देशस्य प्रदेशस्य वा इतिहासः तत्तत् उपपुराणे प्राप्यते। यथा कल्किपुराणे सिंहलदीपस्य वर्णनं विशिष्य विहितं वर्तते। महापुराणानाम् उपपुराणानाम् अनन्तरम् औपपुराणान्यपि स्थलपुराणान्यपि प्राप्यन्ते। नवीनानां पुराणानां रचना अविरतम् अस्माकं परम्परायां जायमाना आसीत्। तेन पुराणानां संख्या निरन्तरं वर्धन्ती आस्त। यानि पुराणानि महापुराणेषु उपपुराणेषु वा न पठितानि तानि औपपुराणानि स्थलपुराणानि वा कथ्यन्ते। औपपुराणमिति कथनेन भारतीयस्य इतिहासस्य विवेचनदृष्ट्या एतेषां महत्त्वं न्यूनम् इति तु न मन्तव्यम्। प्रदेशविशेषस्य स्थलविशेषस्य संस्कृतिः इतिहासः एतेषु विशदतरं विषयीकृते इति एतेषाम् औपपुराणानां स्थलपुराणानां वा विशिष्य महत्त्वं वर्तते अस्माकम् इतिहासस्य परिज्ञानाय। कानिचित् औपपुराणानि मया निदर्शनतया उदाहर्तुं शक्यन्ते। यथा नान्दीपुराणे नान्दीनगरवास्तव्यानां ब्राह्मणानां विशिष्य वर्णनं कृतं। तस्मिन् नगरे ये ब्राह्मणाः आसन् तेषामेव इतिहासः, तेषां समाजः तस्मिन् पुराणे विशदं वर्णितम्। एतत् नान्दीपुराणं जातिविशेषस्य इतिहासज्ञानाय अत्यन्तं महत्त्वपूर्णं वर्तते। पुराणमिदं वन्यपुराणस्य अग्निपुराणस्य वा उपपुराणं मन्यते। स्थलपुराणानि यानि बहूनि सन्ति अथवा बहवः माहात्म्यग्रन्थाः सन्ति, तेष्वपि अस्माकं भारतवर्षस्य इतिहासः नानाप्रकारेण प्राप्यते। यथा सूतसंहिता, मानसखण्डः, काशीरहस्यं, विनायकमाहात्म्यं, बिरजाक्षेत्रमाहात्म्यं, नेपालमाहात्म्यं, मिथिलामाहात्म्यम् इति बहवः माहात्म्यग्रन्थाः सन्ति। तेषु तत्तत् क्षेत्रस्य इतिहासः, भौगोलिकं च ज्ञानम् अस्माभिः प्राप्यते। सम्प्रदायविभाजनदृष्ट्या जैनानां पुराणानि भवन्ति, बौद्धानाम् अवदानसाहित्यं भवति। एतस्य साहित्यस्यापि अस्माकं भारतस्य इतिहासज्ञानाय अत्यन्तं महत्त्वं वर्तते। जैनमतावलम्बीषु पुराणपरम्परा सम्प्रदायानुरोधेन विशिष्य विकासं प्राप्तवती। तत्र 63 शलाकापुरुषाणां चरितनिरूपणपराः पुराणसमकक्षाः नैके ग्रन्थाः विरचिताः अभवन्। केषुचित् ग्रन्थेषु एकस्यैव महापुरुषस्य चरितं कीर्तितं। महापुरुषाणां जीवनचरितनिरूपणात् एते ग्रन्थाः महापुराणानि इत्यपि कीर्तिताः। एतादृशेषु महापुराणेषु विमलसूरिकृतं पौमचर्यो इति प्राकृतभाषोपनिबद्धं काव्यमिदं प्रथमतया परिगण्यते। संस्कृते अमुमेव आश्रित्य रविशेणेन 777 वर्षे 677 ख्रीस्त्वब्दे वा पद्मचरितमिति प्रबन्धः प्राणीयत। ततश्च स्वयंभूः कविः अपभ्रंशे पद्मचरितं निबबन्ध। एतादृश एव अन्यः प्रबन्धो वर्तते अरिष्टनेमिचरितम् इति। पुष्पदन्तकविविरचितो यशोधरचरितम् इति ग्रन्थोऽपि महापुराणप्रथां प्राप। अत्रापि 63 शलाकापुरुषाणां चरितानि कीर्तितानि। एतेषां चरितकाव्यनिरूपणदृष्ट्या, महापुरुषचरितनिरूपणदृष्ट्या अत्यन्तमेव महत्त्वं वर्तते। पुराणानां रचनाकालविषये नानामतानि सन्ति। आधुनिकाः गवेषकाः विशिष्य तत्र RC हाजरामहोदयस्य अनुसन्धानकार्यम् उल्लेखनीयं वर्तते। तेन तत्तत्पुराणस्य रचनाकालः पृथक् पृथक् निर्धारितः। विष्णुपुराणं तृतीय-चतुर्थशतके, मार्कण्डेयब्रह्माण्डपुराणे अन्तरा तृतीयं पंचमं च शतकं विरचिते। वायुपुराणं 5मे शतके, भागवतपुराणं भागवतमहापुराणं 6ठे शतके,
ब्रह्मवैवर्तकूर्मपुराणे 7मे शतके, अग्निपुराणम् 8मे शतके, स्कन्दगरुडब्रह्मपुराणानि 8मशतकम् अभितः, नारदीयं पुराणं 10मशतकम् अभितः विरचितम् इति तस्य मतं वर्तते। अन्येषामपि विदुषां विविधानि मतानि सन्ति। अत्यन्तमेव महत्त्वपूर्णं यद् ज्ञेयम् अत्र वर्तते तत्तु वर्तते पुराणेषु भारतनामकरणस्य इतिहासः। अयं वर्षः भारतवर्षः इति प्रथां नाम वा कथं प्राप इति पुराणेषु वर्णितम्। अस्माकं देशस्य नाम भारतवर्ष इति कथं जातम् इति पुराणेषु इतिहासविशेषस्य उद्धरणपुरस्सरं प्रत्यपादि। तथा हि महाराजस्य नाभे स्तनया आसीत् ऋषभदेवः, ऋषभदेवस्य पुत्रः भरतः, सः भरतः पित्रा दत्तां धरित्रीं शशास, तस्य भरतस्य नाम्ना इदं भारतवर्षम् इति संज्ञां प्राप। यद् उद्धरणं विष्णुपुराणे प्राप्यते तत् अत्र प्रस्तूयते। ततश्च भारतवर्षमतल्लोकेषु गीयते, भरताय यतः पित्रा दत्तं प्रातिष्ठता वनम्। वायुपुराणेऽपि उक्तं, नाभिपुत्रः ऋषभो वनं ययासु भरताय स्वतनयाय, हिमावह्यं दक्षिणं वर्षं ददौ, भरतनाम्ना स वर्षो भारतं वर्षम् इति ख्यातिं जगाम। हिमावह्यं दक्षिणं वर्षं भरताय न्यवेदयत्, तस्मात् तद् भारतं वर्षं नाम्ना विदुर्बुधा इति वायुपुराणे। भारतवर्षस्य वर्णनं नैकेषु पुराणेषु प्राप्यते। तत्र अस्माभिः विशिष्य यद् अवधेयं वर्तते तत् ज्ञातव्यं। यद् अस्माकं देशस्य इतिहासः पुराणेषु वर्णितः, किन्तु देशाभिमानः, देशस्य गौरवमपि तत्र कथं रक्षितं। नैकेषु पुराणेषु अयं श्लोकः आयाति। तत्र भारतदेशस्य भौगोलिकं रूपं तु वर्णितमेव। आसेतोर्हिमाचलं यावत् यत् अस्माकं भारतं वर्षं प्रसृतं वर्तते तस्य भौगोलिकं रूपं तेषां दृष्टिपरिधौ ऋषीणाम् आसीत् इति अस्माभिः ज्ञातुं शक्यते। न केवलं भौगोलिकं रूपं किन्तु तस्य महिमा अपि पुराणकारैः विस्तरेण प्रतिपादितः। अस्य देशस्य कीदृशः महिमा वर्तते, कथं च ऋषयः तस्य महात्म्यगानम् अकुर्वन् इति पुराणेषु अस्माभिः विशद्य ज्ञातुं शक्यते। अयं श्लोकः यः अत्र मया उद्ध्रियते सः श्लोकः अवश्यमेव अस्माभिः स्मरणीयः। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद्भारतं नाम भारती तत्र सन्ततिः। वयं सर्वेपि अस्य देशस्य निवासिनः भारतीयाः। हिमाचलात् आरभ्य सागरं यावत् अयम् एकः देशः वर्तते इति ऋषयः अत्र कथयन्ति। नैकेषु पुराणेषु अयं श्लोकः उद्ध्रियते। अतएव पुराणकाराः वारं वारं स्मारयन्ति यत् भारतवर्षं कीदृशं, तस्य भौगोलिकं रूपं कीदृशं। वयं सर्वेपि एतस्य देशस्य निवासिनः भारतीयाः, वयम् एकसन्ततयः सन्ति इत्यपि ते कथयन्ति। अस्य देशस्य महिमानं वर्णयद्भिः पुराणकारैः अस्य स्पृहणीयता मुहुर्मुहुः कथिता। अयं स्पृहणीयः महनीयः कश्चन देशः वर्तते। विष्णुपुराणे उक्तम्, अत्रापि भारतं श्रेष्ठं जम्बूद्वीपे महामुने कर्मभूमिरियं स्वर्गमपवर्गं च गच्छताम्। अत्रैव निवसता जनेन स्वर्गः अपवर्गश्च उभौ अपि प्राप्तुं शक्यते। पद्मपुराणे उक्तं, सर्वेषामेव भूतानां प्रियं भारतमुत्तमम्। अयं भारतवर्षः महापुरुषाणाम् ईश्वरावतारभूतानां महनीयजनानां कर्मभूमिर्वर्तते। अतएव स्वर्गादपि गरीयान् अयं देशः वर्तते इति पुराणकाराः कथयन्ति। देवाः अपि भारतवर्षवासिनां धन्यतां प्रख्यापयन्ति। भागवते उक्तम् अत्यन्तमेव रमणीयं पद्यं वर्तते, गायन्ति देवाः किल गीतकानि धन्यास्तु ते भारतभूमिभागे स्वर्गापवर्गास्पदहेतुभूते भवन्ति भूयः पुरुषाः सुरत्वात्। देवाः अपि अस्य भारतवर्षस्य महात्म्यं गायन्ति। ते कथयन्ति यत् ये भारतवर्षे निवसन्तः जनाः सन्ति ते धन्याः सन्ति, यतोहि ते अस्यां कर्मभूमौ निवसन्तः स्वर्गं च अपवर्गं च युगपत् साधयन्ति। कुत्रापि विश्वस्मिन्नपि विश्वे कुत्रापि निवासात् भारतभूमौ निवासः एव श्रेयान् इति पुराणकाराः कथयन्ति। कल्पायुषां स्थानजयात् पुनर्भवात् क्षणायुषां भारतभूजयो वरं क्षणेन मर्त्येन कृतं मनस्विनः सन्न्यस्य संयान्त्यभयं पदं हरेः। एवमेव तेषु तेषु पुराणेषु भारतवर्षस्य महिमा वर्णितः वर्तते। तो न केवलं भारतवर्षस्य महिमानं पुराणानि वर्णयन्ति, अपि तु इतिहासस्यापि निरूपणं भारतवर्षस्य पुराणेषु प्राप्यते। पुराणेषु कथं भारतीयस्य इतिहासस्य निरूपणं प्राप्यते इति वयम् इदानीं पश्यामः। पुराणेषु आमनोः महाभारतकालिकं परीक्षितं यावत् इतिहासो वर्णितः।
राज्ञां वंशावल्योऽपि पुराणेषु वर्णिताः सन्ति। अतिप्राचीनत्वात् प्रमाणान्तराभावाच्च एतस्य इतिहासस्य निरूपणम् आधुनिकैः इतिहासकारैः प्रायशो न विधीयते, परन्तु सम्प्रति पुरातात्विकैः साक्ष्यैः पुराणप्रतिपादितस्य अत्यन्तं प्राचीनकालिकस्य इतिहासस्य पुष्टिरपि भवति। अग्निपुराणे 18 स्वायम्भुवमनोर्वंशः वर्णितः। एवमेव पुराणेषु स्वायम्भुवस्वतादिमनूनां वंशावली कीर्तिता वर्तते। श्रीमद्भागवतपुराणानुसारेण भरतवंशजेषु सुमतिरेव इतरपरम्परायां ऋषभदेवः कीर्तितः। तत्र कथं वंशावली प्रचलिता इति श्रीमद्भागवते वर्णितं। सुमतेः देवताजितः देवद्युम्नः, देवद्युम्नस्य परमेष्ठी, परमेष्ठिनः प्रतीहः, प्रतिहर्त्रादयस्त्रयः पुत्राः, तेषु प्रतिहर्तुः भूमादयः, भूम्नः उद्गीतः, ततः प्रस्तावः, प्रस्तावात् विभुः, विभोः प्रथुषेणः, तस्मान्नक्तः, नक्तात् गयः, गयात् चित्ररथः, सुगतिः, अवरोधनः इति 3 पुत्राः। चित्ररथात् सम्राट्, सम्राजो मरीचिः, मरीचेर्बिन्दुमान्, बिन्दुमतो मधुः, मधोर्वीव्रतः, ततो मन्थुः, प्रमन्थुश्च मथो भौमनः, तस्मात् त्वष्टा, त्वष्टुर्विरजः, विरजस्य शतजितादयः, शतपुत्रा अभवन्। एवमेव महती वंशपरम्परा आमनोः श्रीमद्भागवत महापुराणस्य 5 स्कन्धे 15 वर्णिता अस्ति। तत्र विशिष्य महाराजस्य गयस्य प्रजापालकत्वम् उदात्तं च चरितं विस्तरेण अस्मिन् पुराणे विनिबद्धं वर्तते। न केवलम् आमनोः प्रवर्तमाना इयं वंशपरम्परा, किन्तु आधुनिकाः इतिहासकाराः मौर्यवंशं यथा वर्णयन्ति तस्य वंशस्यापि वर्णनं भागवतादिपुराणेषु प्राप्यते। चन्द्रगुप्तमौर्यात् राजवंशाः एतेषु पुराणेषु प्रतिपादिताः सन्ति। भागवतस्य 9 स्कन्धे प्रथमाध्यायात् त्रयोदशाच्च अध्यायात् सूर्यवंशीयाः राजानो वर्णिताः। तदनन्तरं तस्मिन्नेव स्कन्धे चतुर्दशात् अध्यायात् 20तमाच्च अध्यायात् चन्द्रवंशपरम्परा निरूपिता। 21तमे अध्याये अस्मिन् क्रमे भरतवंशः, दिवोदासादिवंशः, अनुद्रुह्युः, तुर्वसु यदूनां च वंशाः। तत्क्रमेण अस्यैव स्कन्धस्य अन्तिमे अध्याये 24तमे यदुवंशवर्णनम् उपक्रान्तम्। अन्तिमे 12 स्कन्धे कलियुगीयराजवंशवर्णनं भागवतकारेण विहितम्। इदं च वर्णनं शुकेन परीक्षिते उपदृष्टित्वात् भविष्यकालरूपेण विहितं वर्तते। तस्य उद्धरणं भवन्तः अवलोकयन्तु। तत्र आधुनिकाः इतिहासकाराः यथा इतिहासस्य प्रतिपादनं कुर्वन्ति तथैव आमनोरारभ्य चन्द्रगुप्तमौर्यं यावत् 35 राजानः तत्र वर्णिताः कीर्तिताः वा सन्ति। ग्रीकदेशस्य इतिहासकारैरपि स्वदेशस्य इतिहासः यथा वर्णितः तेन साम्यं वर्तते। कालदृष्ट्या यथा ग्रीकदेशे अयं राजा तदानीं शास्ति स्म, तदानीं भारतवर्षे कः राजा शासनम् अकरोत् इति उभयोः तत्र साम्यं वा अस्माभिः सम्पुष्टिरपि पुराणे वर्णितस्य इतिहासस्य ग्रीक इतिहासकारैः वर्णितस्य स्वेतिहासस्य च उभयोः तुलनां कृत्वा अस्माभिः तस्य सम्पुष्टिः पुराणप्रतिपादितस्य इतिहासस्य कर्तुं शक्यते। ग्रीकपरम्परायां मनुस्थानीयो डायोनिससः वर्तते। चन्द्रगुप्तस्य च अभिधानं सेण्ड्रोकोटस् इति तैः विहितम्। डायोनिसात् सेण्ड्रोकोटसं यावत् ग्रीक इतिहासकारैः 53 राज्ञां शासनं वर्णितं। तो एतेन किञ्चित् साम्यम् अस्माभिः ज्ञातुं शक्यते पुराणप्रतिपादितस्य इतिहासस्य ग्रीक इतिहासकारैः वर्णितस्य अस्माकम् इतिहासेन सह। यदुः, तुर्वसुः, द्रुह्युः, अनुः, पुरुश्च इति 5 जनाः ऋग्वेदे वर्णिताः। यदोः वंशजाः यादवाः, पुरोश्च वंशजाः पौरवाः। एवमेव द्रुह्युवंशीयाः राजानः, अनुवंशीयाः राजानः ते कुत्र कुत्र शासनं चक्रुः इति पुराणेषु प्रतिपादितं। द्रुह्युवंशीयाः राजानः गान्धारदेशे राज्यं स्थापयामासु। एतेषां राजवंशानां यद्विवरणम् अग्निभागवतादिपुराणेषु प्राप्यते तत् जलप्लावनात् महाभारतयुद्धं यावत् प्राचीनभारतीयस्य इतिहासस्य निर्धारणाय अतीव उपादेयं। पार्जिटर् महोदयोऽपि एतदेव मनुते। अल्तेकर महोदयस्यापि अयमेव आशयो वर्तते यद् यथा पुराणेषु आन्ध्र, मौर्य, शिशुनागादि वंशानाम् इतिहासः प्रामाणिकतया वर्णितः महाभारतयुद्धाच्च यः इतिहासः तेषु वर्णितः सः वस्तुतः प्रामाणिकः एव। एवमेव वायु, ब्रह्म, मत्स्य, कूर्मादिपुराणेषु प्रतिपादितराजवंशानां या वंशावल्यः प्रदत्ताः सन्ति एतेषु पुराणेषु तेषु तत्र किञ्चित् अन्तरं वयम् अवलोकयामः।
किन्तु ब्रह्माण्ड विष्णु भागवत गरुड़ देवी भागवत विष्णु धर्मोत्तर पुराणेषु याः वंशावल्याः प्रदत्ताः सन्ति ताः समानाः सन्ति, तत्र तथ्यात्मकतां दूरीकुर्वन्ति बुद्ध प्रकाश आर्सी हाजरा अल्तेकर पार्जिटर प्रभृतयो विद्वांसः। केचन रोमिला थापर प्रभृतयस्तु पुराणानां वंशावलीषु प्रामाणिकः इतिहासो नास्ति, भारतीयजनानां विकासः विस्तारश्च सामान्यतया ज्ञातुम् अवश्यं शक्यते इति आग्रहम् अवश्यं प्रकटीकुर्वन्ति। किन्तु सम्प्रति नैके तादृशाः विद्वांसः सन्ति ये पुराणानां राजवंशावलीवर्णनस्य आधुनिक इतिहासनिरूपणेन साम्यं च स्वीकुर्वन्ति, तस्य सम्पुष्टिं ते प्रतिपादयन्ति। क्वचित् क्वचित् कलियुगवर्णनव्याजेनापि पुराणेषु इतिहासस्य उद्घाटनं विहितं। यथा अग्निपुराणे कलियुगवर्णनप्रसङ्गे 16 अध्याये बुद्धस्यापि अवतारः तत्र वर्णितः। एवं क्वचित् क्वचित् वैदिकपरम्परानुसारिषु पुराणेषु बौद्धजैनमतावलम्बिनां शासकानां वर्णने मौनं दृश्यते, अन्यथा करणमपि दृश्यते। तत्र यथा पूर्वम् अस्माभिः उक्तं यद् बौद्धानामपि साहित्यं वर्तते अवदानसाहित्यं, जैनानां पुराणानि वर्तन्ते। एतत् साहित्यं बौद्धानां जैनानां तत्र अवश्यं भारतीय इतिहासस्य पुनर्निर्माणे साहाय्यं ददाति। विशिष्य नागवंश वाकाटकवंशयोः राज्ञां वर्णने पुराणानां विवेचनं प्रामाणिकं स्वीक्रियते आधुनिकैरपि इतिहासकारैः। स्वायम्भुव मन्वन्तरे स्वायम्भुवो मनुः शतरूपा चाद्ये दम्पती आस्ताम् इति बहुशः पुराणेषु प्रतिपादितं। तयोस्तनयः उत्तानपादः, तस्य वंशजानां वर्णनं भागवते प्राप्यते। चतुर्थे स्कन्धे ध्रुव अंग वेन पृथु प्रभृतीनां राज्ञां शासनं निरूप्य पृथुवंशे प्राचीनबर्हिः पुरञ्जनौ इति द्वौ राजानौ वर्णितौ। पंचमे स्कन्धे प्रियव्रतस्य वंशे अग्निध्र मेधातिथि वपुष्मान् ज्योतिष्मान् द्युतिमान् हव्य सवनाः जम्बू प्लक्ष शाल्मली कुश क्रोञ्च शाक पुष्कर द्वीपेषु शासकाः अभूवन् इति भागवतकारेण वर्णितम्। इत्थं भागवते यः इतिहासः वर्णितः वंशावल्यश्च प्रदत्ताः, तस्य वर्णनस्य तासां वंशावलीनां च सम्पुष्टिः अन्येषु पुराणेषु यद्वर्णनम् इतिहासस्य कृतं तेन कर्तुं शक्यते। यथा ब्रह्माण्डपुराणे उक्तं क्ष्वाकुश्च नृगश्चैव दृष्टः शर्यातिरेव च नरिष्यन्तश्च विख्यातो नाभागोदिष्ट एव च करुषश्च प्रषध्रश्च प्रांशुश्च नवमस्मृतः मनोर्वैवस्वतश्चैते नवपुत्राः सुधार्मिकाः इति मनोर्ये नवपुत्राः वर्णिताः ते भागवतपुराणेऽपि इत्थमेव वर्णिताः सन्ति। यथा भागवतस्य उद्धरणम् अत्र अस्माभिः दीयते। इक्ष्वाकु नगशर्याति दिष्ट धृष्ट करुषकान् नरिष्यन्तं प्रषध्रं च नभगं च कविं विभु। इत्थम् अन्येषु पुराणेषु मनोः नवपुत्राणां नामानि यानि दत्तानि यथा मार्कण्डेये मत्स्येवा तानि समानान्येव सन्ति। एवमेव नाभागादिष्टस्य वंशजानां कीर्तनं ब्रह्मपुराणे हरिवंशे अग्निपुराणे वायुपुराणे च यद् दत्तं वर्तते तत् समानमेव वर्तते। अग्निपुराणे स्वयंभुवस्य मनोर्वंशः 18, कश्यपस्य वंशस्य 39तमे अध्याये वर्णितः वर्तते। सूर्यवंश कीर्तनम् अस्मिन् पुराणे 73-200तमे 273तमे अध्याये तथैव चन्द्रवंश कीर्तनं 74-200तमे अध्याये विहितं वर्तते। एवमेव वराहपुराणे 37-37 प्राचीनेतिहासवर्णनं भारतवर्षसम्बद्धं विहितं वर्तते। भागवत विष्णुआदिपुराणेषु मौर्यवंशभवानां भूपानां अस्माभिः कालगणना दृष्ट्या 68-300तम ईस्वी पूर्वतः आरभ्य 80-100 ईस्वी पूर्ववर्षं यावत् यद् राज्ञां शासनं वंशावल्यश्च तद् विशिष्य महत्त्वपूर्णं वर्तते इतिहासनिरूपणदृष्ट्या। मत्स्यपुराणे आन्ध्रवंशीय राज्ञां वर्णनं यत् प्राप्यते तत्तु 25-200तमात् वर्षात् यद् इतिहासस्य प्रचलनम् अभवत् तस्य वर्णनं प्रस्तौति। वायुपुराणे गुप्तवंशस्य नरेशानां वर्णनं विहितं वर्तते। प्रायः सर्वाणि महापुराणानि क्रिस्तोः 9 शतकात् पूर्ववर्तीनि सन्ति इति तेषु कान्यकुब्जनृपतेः हर्षवर्धनात् परवर्ती इतिहासः प्रायशः नैव वर्णितः। भविष्यपुराणे अवश्यमेव भविष्यनिरूपणदृष्ट्या परवर्ती इतिहासः वर्णितः वर्तते। एतादृशानि पुराणानि अन्यान्यपि सन्ति येषु भविष्यनिरूपणदृष्ट्या परवर्ती इतिहासः वर्णितः वर्तते। भविष्यपुराणे तु ऊनविंश शतके आङ्ग्लशासनं यावत् भारतवर्षस्य इतिहासः वर्णितः वर्तते। ब्रह्माण्डपुराणस्य द्वितीये अंशे भारतवर्णनेन सह भरतस्य शासनं वर्णितं। चतुर्थे अंशे सूर्यवंशभवानां चन्द्रवंशभवानां च भूपानां चरितानि वर्णितानि। अस्मिन्नेव अंशे मगधनगरस्य वर्णनं विधाय
तत्रत्यानां शासकानां नन्दवंशीयानां मौर्यवंशजानां च विवरणं विधाय कल्केरवतारस्य भविष्यवाणी ब्रह्माण्डकारेण विहिता। शिशुनागवंशस्य राजानः तत्र वर्णिताः सन्ति। काकवर्णः, क्षेमधर्मा, बिम्बिसार, अजातशत्रु, दर्शक, उदायी, नन्दवर्धन, महानन्द इति। एतेषां राज्ञां नन्दवंशभवानां भूपानां च तथैव महापद्मस्य 8 पुत्राः ये कौटिल्येन उत्सादिताः तेषां नाशं कृत्वा असौ चन्द्रगुप्तमौर्यं राज्ये स्थापयामास। अयम् इतिहासः भागवतवायुवादिपुराणेषु भविष्यकथनसरण्या वर्णितः वर्तते। वायुपुराणस्य अयं तत्र श्लोकः पठनीयः। उद्धरिष्यति तान् सर्वान् कौटिल्यो द्विरष्टभिः भुक्त्वा महीं वर्षशतं नन्देन्दुः स भविष्यति। भागवतेऽपि उक्तं भाव्यं बार्हद्रथं तस्य अमात्यो हत्वा प्रद्योतं राजपदे नियोक्ष्यति। प्रद्योतस्य पुत्रः पालकः स्यात्, पालकस्य विशाखयूपः, तस्य राजकः, राजकस्य नन्दिवर्धनः। एते 5 राजानः 38 भोक्ष्यन्ति पृथिवीं नृपाः इति 12 स्कन्धे। ततः शिशुनागः, काकवर्णः, क्षेमधर्मा, क्षेमधर्मस्य विधिसारः। अत्र किञ्चित् पाठान्तरं स्यात्। बिन्दुसारः इति पाठः ग्राह्यः स्यात्। तस्य बिन्दुसारस्य अजातशत्रुः, तस्य दर्भकः, दर्भकस्य अजयः, अजयस्य नन्दिवर्धनः, तस्य महानन्दी। एते 10 शिशुनागवंशीयाः 60-103 वर्षाणि राज्यं करिष्यन्ति इति भागवते उक्तं। महानन्दिनः महापद्मपतिः समुत्पत्स्यते। तस्य वंशजेषु महापद्मः परमप्रतापी द्वितीयो भार्गवो भविष्यति। तस्य 8 सुमाल्यप्रमुखाः सुताः भविष्यन्ति। एतान् नवनन्दान् द्विजः कश्चित् प्रपन्नान् उद्धरिष्यति इति भागवते वचनम् आयाति। तेन कौटिल्येन नन्दवंशस्य विनाशः इति यः इतिहासः अस्माकं भारतवर्षस्य वर्तते सः सूचितः। तेषु विनष्टेषु मौर्यवंशः आरप्स्यते। अस्मिन् वंशे चन्द्रगुप्तमौर्यं स एव द्विजो राजानं विधास्यति। चन्द्रगुप्तस्य सुतो वारिवारः, तस्य अशोकवर्धनः, तस्य सुयशसः, संगतः, संगतस्य शालिशूकः, तस्य सोमशर्मा, सोमशर्मणः शतधन्वा। एते 10 मौर्यवंशभवाः भूपाः 37 वर्षाणि राज्यं करिष्यन्ति इत्यपि भागवतस्यैव 12 स्कन्धे वर्णितं वर्तते। मौर्यं बृहद्रथं, तस्यैव सेनापतिः पुष्यमित्रो हनिष्यति। तेन शुङ्गवंशस्य तत्र प्रवर्तनं स्यात्। पुष्यमित्रशुङ्गस्य पुत्रो अग्निमित्रो भविष्यति। अग्निमित्रस्य सुज्येष्ठः इति क्रमेण 10 शुङ्गाः भोक्ष्यन्ति भूमिं वर्षशताधिकम् इत्यपि तत्र सूचितं। स्वेच्छाचारिणं शुङ्गं देवहूतिं न तदीयो अमात्यः कण्वो हनिष्यति। एवम् अवसिते शुङ्गवंशे कण्ववंशः आरप्स्यते। काण्वायनाः राजानः 45-103 वर्षाणि राज्यं करिष्यन्ति। तत्र सुशर्माणं काण्वं तस्य भृत्यः बली वृषलो हनिष्यति। तेन आन्ध्रवंशः प्रवर्तिष्यते। आन्ध्रवंशीयानां 30 राज्ञां नामानि भागवतकारेण कीर्तितानि सन्ति। ते 55-400 वर्षाणि राज्यं करिष्यन्ति इति सूचितम्। ततः आभीरवंशीयाः, ततः 10 गर्धभवंशीयाः, अनन्तरं च यवनानां तुरुष्काणां राज्ञां शासनं भविष्यति। एवं भागवतकारेण अस्मिन्नेव प्रसङ्गे बाल्लीकानां, कोसलानाम्, आन्ध्राणां, निषधानां, मागधानाम् अपि राज्ञां वर्णनं कृतं वर्तते। विशिष्य पुराणानां न केवलं प्राचीन इतिहासस्य विज्ञानदृष्ट्या विशिष्टज्ञानदृष्ट्या वा महत्त्वं वर्तते, क्षेत्रविशेषस्य भौगोलिकलक्षणपरिज्ञानाय अपि पुराणानाम् अत्यन्तमेव महत्त्वं वर्तते। अनया धिया स्कन्दपुराणस्य अत्यन्तमेव अनतिसाधारणं महत्त्वं वर्तते इति न तत्र संशीतिः। तत्र काशीखण्डे काशीस्थानि नानातीर्थस्थलानि वर्णितानि सन्ति। भौगोलिकं तत्र सर्वं परिज्ञानं भवति। अस्माकं देशस्य गिरयः, नद्यः, तीर्थानि तत्र विशिष्य वर्णितानि सन्ति। रेवाखण्डे तत्र नर्मदाक्षेत्रवर्तीनि तीर्थस्थलानि कीर्तितानि सन्ति। एवमेव तत्र अम्बिकामाहात्म्यखण्डः वर्तते। तत्र नेपालदेशस्य तीर्थस्थलानि, तस्य इतिहासः, भौगोलिकं च स्थलजातं सर्वं वर्णितं वर्तते। एवमेव अन्यान्यपि पुराणानि सन्ति येषु क्षेत्रविशेषस्य विशदं वर्णनं प्राप्यते। अत एव न केवलं राजनीतिकस्य इतिहासस्य परिज्ञानाय, वंशावलीनां ज्ञानाय पुराणानां महत्त्वं वर्तते, किन्तु अस्माकं देशस्य यद् भौगोलिकं स्वरूपं वर्तते तत् क्षेत्रविशेषस्य यद् निरूपणं वर्तते तत् पुराणेषु अस्माभिः साङ्गोपाङ्गनिरूपणपुरस्सरं प्राप्यते। एतेन अस्माकं देशस्य विशदः इतिहासः पुराणेषु
कीर्तितः इति वयं वक्तुं शक्नुमः। अन्यच्च धार्मिक इतिहासदृष्ट्या धार्मिकस्य इतिहासस्य निरूपणदृष्ट्या पुराणानां विशिष्यमहत्त्वं वर्तते। वंशवर्णनेन वंशानुचरितवर्णनेनापि प्रसङ्गवशात् धार्मिकस्य तत्तत्सम्प्रदायानां प्रादुर्भावविकासयोः ऐतिह्यं वर्ण्यते, परन्तु केषुचित् पुराणेषु सम्प्रदायविशेषस्य उत्पत्तिः विकासयात्रा सविशं निरूपिता। यथा भागवतपुराणे तृतीयस्कन्धस्य 23-24 कपिलस्य मुनेः जन्म चरितं वर्णयित्वा पुराणकारस्तस्य सांख्यमतं निरूपयति। चतुर्थे स्कन्धे प्रथमेऽध्याये कश्यप अत्रि दुर्वाससां ऋषीणां वंशपरम्परा कीर्तिता। ब्रह्माण्डपुराणस्य चतुर्थे अंशे जैनबौद्धधर्माणामपि आविर्भावः वर्णितः। न केवलं भारतीयानां शासकानां वर्णनं पुराणेषु प्राप्यते, क्वचित् वैदेशिकशासकानाम् अपि वर्णनं प्राप्यते। यतोहि ये क्वचित् ग्रीकराजानः अत्र आगताः यवनैः शासनं विहितं तेषामपि उल्लेखः पुराणेषु प्राप्यते। श्रीमद्भागवतस्य एकस्मिन् हस्तलेखे डेमेट्रिस् इति भारतीयपरम्परायां दिमित्र इति ख्यातस्य तथैव मेनेण्डरस्य भारतीयपरम्परायां मिलिन्द इति ख्यातस्य अनयोः द्वयोः राज्ञोः वर्णनम् एकस्यां मातृकायां प्राप्यते। श्लोकः इत्थं वर्तते। तेषां 13 सुताः भवितारश्च वाल्लिकाः पुष्पनिद्रोऽथ राजन् दिमित्रोऽस्य तथैव च। पुष्पनिद्रः इति भ्रमरः, मिलिन्दः मिनेण्डर् इति राजा अत्र, तथैव दिमित्रः इति तु डेमेट्रिस् इति राजा अत्र सङ्केतितः वर्तते। भविष्यपुराणस्य अत्यन्तं महत्त्वं वर्तते मध्यकालिकस्य इतिहासस्य निरूपणदृष्ट्या। न केवलं मध्यकालिकस्य अपि तु आधुनिकस्य इतिहासस्य निरूपणदृष्ट्या अपि भविष्यपुराणस्य अनितरसाधारणं महत्त्वं वर्तते। यतोहि अत्र अक्बरस्य शासनं वर्णितं वर्तते। अक्बरे शासति तुलसीदास, मीराबाई, रैदास इत्यादयः ये महापुरुषाः अभूवन्, तेषां वर्णनं भविष्यपुराणकारेण विहितं। क्रिस्तुः प्रादुर्भूतः स भारतम् आगतः इत्यपि क्राइस्ट् इति यः स्मर्यते महापुरुषः, क्रिश्चियन् धर्मप्रवर्तकः, तस्यापि वर्णनं भविष्यपुराणकारेण विहितम्। एवम् इतिहासस्य तत्र अद्यतनत्वं विधाय भविष्यकथनरीत्या विकटावत्याः आङ्ग्लपरम्परायां विक्टोरिया इति नाम्ना विख्यातायाः तस्याः राज्ञः अपि वर्णनं भविष्यपुराणकारेण तत्र विहितं वर्तते। आङ्ग्लशासनं तत्र सूचितं वर्तते। ईस्ट् इण्डिया कम्पनी तस्याः अत्र आगमनम्, आङ्ग्लानाम् उद्योगः, तैः स्वकीयस्य राज्यस्य विस्तारः, एते प्रसङ्गाः भविष्यपुराणकारेण सूचिताः सन्ति। वस्तुतः भविष्यपुराणे तु भारतीय इतिहासस्य तादृशाः नैके प्रसङ्गाः उद्घाटिताः सन्ति, ये प्रसङ्गाः आधुनिकैः इतिहासकारैः गवेषणीयाः सन्ति। इत्थम् अस्माभिः अवलोकितं यत् पुराणसाहित्यं तु विशालं वर्तते, तस्य परिधिः अत्यन्तं विशालः वर्तते। महापुराणानि सन्ति, 18 महापुराणानि सन्ति, एवमेव उपपुराणानि सन्ति। क्वचित् उपपुराणानां संख्या 18 इत्येव कीर्तिता, किन्तु यथा अस्माभिः परिगणना कृता तत्र उपपुराणानां संख्या अपि 30 कल्पं भवति। न केवलं महापुराणानि उपपुराणानि अपि तु स्थलपुराणानि औपपुराणान्यपि सन्ति, अन्यान्यपि पुराणानि सन्ति। एतेषु भारतीयस्य इतिहासस्य ज्ञानाय दुर्लभा सामग्री क्वचित् अस्माभिः प्राप्यते। वस्तुतः अनुद्घाटितान् पक्षान् पुराणसाहित्यं प्रस्तौति भारतीयस्य इतिहासस्य परिज्ञानाय। यथा श्रीमालपुराणं वर्तते, तत्र श्रीमालनगरस्य विशिष्टं वर्णनं प्राप्यते। नान्दीपुराणं वर्तते, तत्र जातिविशेषस्य ब्राह्मणसम्प्रदायविशेषस्य तत्र विशद्य इतिहासः निरूपितः वर्तते। कल्किपुराणे तत्र सिंहलदीपस्य वर्णनं वयं प्राप्नुमः। नीलमतपुराणे कश्मीरदेशस्य समग्रः इतिहासः, जातीयः इतिहासः, सांस्कृतिकः इतिहासः, भौगोलिकः इतिहासः निरूपितः वर्तते। न केवलं राजवंशावलीनां वर्णनदृष्ट्या अपि तु जनजाति इतिहासनिरूपणदृष्ट्यापि पुराणानां महत्त्वं वर्तते। यतोहि अस्य देशस्य नैकासां जनजातीनां नानाजनानां वा वर्णनं पुराणकाराः कुर्वन्ति। अस्य देशस्य माहात्म्यपरिज्ञानाय महिमा यः वर्णितः वर्तते पुराणेषु, तेन अस्मासु देशगौरवभावना जागरिता भवति पुराणानाम् अनुशीलनेन। यतोहि एतद्देशप्रसूतस्य सकाशादग्रजन्मनः स्वं चरित्रं शिक्षेरन् पृथिव्यां सर्वमानवाः इति मनुना यद् मनुस्मृतौ कीर्तितं
तदेव पल्लवयन्ति पुराणानि ते कथयन्ति यत् आसेतोरा हिमाचलम् अयं देशः एकः वर्तते, अस्य वयं सर्वेपि सन्तानाः स्मः, भारती तत्र सन्ततिः इति पुराणकाराः कथयन्ति। तेन न केवलम् अस्माकं देशस्य गौरवम् अस्माभिः ज्ञातुं शक्यते पुराणानाम् अनुशीलनेन, अपि तु पुराणेषु बहवः तादृशाः प्रसङ्गाः उद्घाटिताः सन्ति येषाम् अनुशीलनेन भारतीयस्य इतिहासस्य अद्यतनत्वं साधयितुं शक्यते। भारतीय इतिहासे या रिक्तता वर्तते भारतीय इतिहासनिरूपणे, तस्याः रिक्ततायाः पूर्तिः अस्माभिः कर्तुं शक्यते। अत एव पुराणानां स्रोतांसि सम्यक् नैव समायोजितानि सन्ति अस्माकम् इतिहासस्य लेखने। अत एव इतिहासस्य लेखने पुराणानां स्रोतसाम् उपयोगं विधाय भारतीयस्य इतिहासस्य सामग्र्यं समग्रता वा विधातुं शक्यते इति वयं वक्तुं शक्नुमः। धन्यवादाः।